श्रीमत्यै गोदायै नमः श्रीमते रामानुजाय नमः श्रीमते निगमान्तमहादेशिकाय नमः श्रीमते श्रीरङ्करामानुजमहादेशिकाय नमः श्रीमते श्रीवराहमहादेशिकाय नमः अस्मद्गुरुपरम्पराय नमः गुरुभ्यस्तद्गुरुभ्यश्च नमो वाकमधीमहे वृणीमहे च तत्राद्यो दम्पती जगताम्पती श्रीविष्णुचित्तकुलनन्दनकल्पवल्लीं श्रीरङ्गराजहरिचन्दनयोगदृश्यां साक्षात् क्षमां करुणया कमलामि वाण्यां गोदामनन्यं प्रपद्ये नमस्सभाईसर्वेभ्यः ऐषमवर्षीय नामक शुभकृत् नामकवर्षीय तिरुपावी उपन्यासः संस्कृते क्रियमाणः वर्तते अनेन जनेन डाक्टर् श्रीरां जगन्नाथः इति नाम्ना महाभाग्यम् एव एतत् अस्य जनस्य यतोहि अस्य जनस्यापि संस्कृतं संस्कृत र भवेत ාनमप संस्कत तरम भवेत इही भागवतानाम आशही सतए तेशाम आजम श्रसी निधायय प्रवर्तते अයम जना त्रिप्पावै इति प्रबन्धस्य त्रिंशत् पद्यानि सन्ति इति वयं जानीमः अष्टाविंशतिपद्यानां अर्थान् वयं दृष्टवन्तः षट्पञ्चकरूपेण भाविते अस्मिन् प्रबन्धे आद्यपञ्चकेन श्रीविशिष्टाद्वैतमतस्य सारः उक्तम् अभवत् तदनन्तरं तत्त्वं हितम् उपायः इत्यादीनपि विशदीकृतवती गोदादेवी प्रपत्तिर्नाम उपायो हि व्रतम् इति नाम्ना असूच्यत तस्य करते किम कर्तव्यम किम न कर्तव्यम भगवतः पञ्च स्थितिः पञ्चरात्र आगम मनसते पञ्च स्थितिः याः वर्तन्ते ताः अपि उक्ताह आसं में तदनन्तरं याः गोपकन्याः व्रते भागं स्वीकृतवत्यः तासां प्रबोधनं जातं षष्टपद्यमारभ्य पञ्चदशपद्यपर्यन्तं पूर्वपञ्चकेन दशपद्यानि एतानि पूर्वपञ्चकेन ये कन्याः कृष्णानुभवे मुग्धाः ताः बो प्रबोधिताः परपञ्चकेन अपरपञ्चकेन याः बालिकाः कृष्णानुभवे लब्ध अवसराः लब्ध अवकाशाः ताः प्रबोधिताः तदनन्तरं साक्षात् नन्दकूपस्य गृहं गत्वा नन्दकोपं यशोदां बलरामं कृष्णं नपिन्यदेवीम् एतान् सर्वानपि प्रबोध्य कृष्णस्य स्तुतिं

अंग अंगंबन वाद्यशेष आत्मना कैंकर्यम वा। साक्षा तर कैंकर्य प्रयोजन नस्त निष्प्रयोजन तदेव तदव अनेन पद्यन अद्यतन पद्यन

பத்தியம் இவம் பவதி சிற்றஞ்சிறுகாலே வந்துன்னைச் சேவித்து உன் பொற்றாமறையடியே போற்றும் பொருள் கேளாய் பெற்றம் மே குலத்தில் பிறந்து நீகுற்றே வலுங்களை கொள்ளாமல் போகாது இற்றை பருகொள்வான் அன்றுகான் கோவிந்தா எற்றைக்கும் ஏழு பிறவிக்கும் உந்தன்னோருற்றோமே யாவோம் உனக்கே நாமாற்றிவோம் மத்தினங்காமங்கள் மாற்றேலோ ரெம்பாவாய் சிற்றம் சிறுகாலே வந்து சேவித்து உன் புற்றா மறியடியே போற்றும் பொருள் கேளாய் பெற்றம் துண்ணும் குலத்தில் பிறந்து நீ குற்றேவல் எங்களை கொள்ளாமல் போகாது இற்றை பலகொள்வான் அன்றுகான் கோவிந்தா எற்றைக்கும் ஏழு பிறவிக்கும் உந்தன்னோடு உற்றோமே யாவோம் உனக்கே செய்வோம் நாமாட்சம் மற்றினங்கமங்கள் மாற்றோ சிறு காலே காலே சிறு காலே சிற்றம் சிறு காலே இவ்வளவு வியாதி வியான்கிறேன் பிரல காலே இருக்கே உஷா கால சிறு காலே प्राथकास्य आरंभ समये उषाखाले इति भावः प्रत्यस्य समयः साये भवति त्रिवादनात् परियंतम् पञ्चवादनात् पूर्वमिति इति अक्तम् शक्यते त्रिवादनात् आरब्ये अथवा साध चतुर चतुरवादनापरियंतम् ब्राम्ह मुहूर्तम् मुहूर्तः इति उच्यते

सन्निधि प्राप्य भवान यत्र कुत्रापि भवति तत्र आगत्य वंद तलेपैदोम इति पूर्वमेव उक्तं गोदया श्री भाष्यकाराः तेषां वैकुंठ गद्याक्य प्रबंधे एवं वदन्ति इति भगवत्परिचर्यायाम् आशां वर्धयित्वा तयैव आशया तत्प्रसाद् तत्प्रसाद उपबृंहितया भगवन्तम् उपेत्य भगवन्तम् उपेत्य वन्द अडैन्द् प्राप्य दूरादेव भगवन्तं शेषभोगे श्रिया सह आसीनम् उपविष्टं भगवन्तं प्राप्य श्रिया सह आसीनं भगवन्तं प्राप्य अत एव

इति याचमानः प्रणम्य अनन्तरम् एकं प्रणम्य शब्दम् आयाति शब्दः आयाति चतुर्वारं प्रणम्य इति भावः अतः एव अस्माकं पूर्वजाः अपि अपि प्रायेण चतुर्धा चतुर्पर च, चतुर्वारं प्रणमन्ति भगवन्तम् आचार्यनपि வந்து உன்னை சேவத் ராம் நமஸ்து வனங்கி இது உச்சத்தை தமிழ் பாஷா உன் பொற்றா மரையடி எற்றம் பொருள் கேளாய் பொற்றாமரை பொன் பொற்றாமன் சுவர்ணம் தாமரை பங்கஜம் பகவ

ය චනයෝහ යව परරිචරயாම් කਸ්‍යමහ ඉති भाහ ਤව பிரාපකਸචය பிரාපයති සහ பிரපකහ චන ව பிரපක චරන ඒව प्रාපයව ඉතිතුम ශख्य කදන් කමළමල පාදම්කාண்டළமே විඩேවිද වனையா எனන வெல்லாம்.

तमेव सूचयन्ति षटकोप महामुनयः उन् अडिक्कु अमर्न्दु पुगुन्देने इति अहं प्रविशामि तव चरणयोः मध्ये अहम् प्रविशामि तत्रैव स्थित्वा उपविश्य तत्रैव भवामि इति इति भावः प्रविश्य सम्यक् प्रविश्य तत्रैव भवामि इति भावः पोट्रुं पुरुल् केलाय शृणु तावत् अर्थः पुरुषार्थः परमपुरुषार्थः एतदेव कैङ्कर्यमेव तव शरणयोहो कैंकर्यम इति भावः पोत्रम् उरुल केलाय तरी अत्र पराशर भट्टार्यः हा एवं हास्यार्थम् उक्तवन्तः हा। इत्युक्ते, इत्युक्ते मात्रे भगवान कृष्णः तेषां कृते परै इत्याख्य चर्म दत्तवान् एतदेव खलु युष्माभिः याच्यते इति ගोප एवම් उक्तවत है හ कृष्්णमගොපකुල भूवा इधන मද බुद්धि भाාती विभाාति අස්माකමව දධ्याාතික මධිගतया खादवा තवा බुद්धි ही इधනම්මදतैया वර්තත ඉති හසයන අවදन ඉति,

किमर्तम भगवान गोकुले गोपालः अभवत् वदन्ति श्री भाष्यकाराः गीता भाष्य ग्रंथे तत्र उपोद्घाते एवम् समाधानं ददति अस्मदीद अस्मदादीनामपि समाश्रयणीयत्वाय अवतीर्य उर्व्यां सकलमनुजनयनविषयतां गतः परावरनिखिलजनमनोनयनहारिदिव्यचेष्टितानि कुर्वन् पूतनाशकट म शकटयमलार्जुनारिष्टप्रलम्बधेनुका कुबलया पीडचानूरमुष्टिकतोसल मुष्टिकतोसल कंसादीन्निहत्य अनवधिकदया सौहार्दानुरागगर्भावलोकनालापामृतैः विश्वम् आप्याययन् निरतिशयसौन्दर्यसौशील्यादिगुणगणाविष्कारेण अक्रूरमालाकारादीन् परमभागवतान् कृत्वा इति भक्तियोगम् अवतारयामास इति समापयन्ति अस्मदादीनामपि समाश्रयनीत्वाय अहो परमसौशील्यम् एतत् सौलभ्यम् एतत्

आज्ञा कोल्लामल्पोहाद् अनुज्ञा अनुज्ञाकैङ्कर्यम् इति उच्यते अस्मिन् मते आज्ञाकैङ्कर्यं तावत् विहितानि विहितं भवति अनुज्ञा अनुज्ञाकैङ्कर्यं गुरोः अनुज्ञां स्वीकृत्य आचार्य अनुज्ञां स्वीकृत्य यत्किमपि अधिकतया क्रियते तत् अनुज्ञाकैङ्कर्यम् इति

सप्त सप्त इति एकोन पंचाशत अभी भवेत ये ये प्रविक्कम अत्र ही शंका है शंका जायते शंका भगवंतम प्राप्तवती गोदा देवी उपाय अनुष्ठितवती तरही तया मोक्षा गंतव्य है किंतु सा इट्रेक ये पिविकम की किमत पुनर्जन्म की वदा तूर्वाचार्यव भगवत प्रिया देवी दी यद भगवत अवता भविष्य तरी दी अवता भविष्य खलु अत आगत्यापि

ஸ்ரீபேகுண்டம் பிரப்பாடி பகவத்த அதுவா பகவரியம் கரிஷ இற்றைக்கும் ஏழு பிறவிக்கும் உந்தன்னோரு உற்றோமே யாவோம் உனக்கே நாமாட்செய்வோம் மற்றம் காமங்கள் மாற்று உந்தன்னோரு உற்றோமே யாவோம் यत्र कुत्रापि त्वं भवेहे त्वमेव अस्माकं गतिहि एतो हि अस्माकं यः संबंधः वर्तते शरीरात्मा भावः यह वर्तते सह संबंधः न त्वयापि न अस्माभिरपि భజనం కతుం శమే సర్వంధు అస్మాకం త్వరవబంధు పునః శ్రీభాష్యకారాణం గద్యం స్మర్యేదా కదాహం భగవంతం నారాయణం మమలనాథం మమ కులైవతం మమ కులం మమ భోగ్యం మమ మాతరం మమ పితరం మనసర్వం సాక్షాత్ కరవాని చక్షుషా ఇది త్వరా వర్త జీవాత్మన ఎ సహ శ్రీవైకుంఠం గచ్చన్ అది త్ర గరజానదీం తీర్చ నీయ భగవంతం ప్రతి స నీయ తద తిరుపతిక్షేత్రే వే ధావామ ගොවින්ද ගොවින්දා තියුතුවා ජනාහහා භද්ත ජනහ ධාවන්ති කළු දවත කද හම් භගවන්තම් චක්ෂෂා සාක්ෂාත් කරවානී ඉතිහි තස්සේ වෙවරනම් ක්‍රියතේ භර්ෂගාරෙහි තතර කින්වා භවතද. අත උන්දන් නෝඩ උට්‍රෝම යාාවෝම් මනකේ නාමාචශේවෝම් යම්තු තවයිව කැන්කරියම් කරෂයාාමහ නැ. अन्यस्य कस्यापि यतो हि पेट्रताय नीये प्रपित तंदयनी इति हि प्रिय दुर्बंधादि इत्याख्यस्य प्रबंधस्य पद्यं भवति स्वामी षटकोप <coughs> स्वामीभिः षटकोपैः रचित रचिते प्रबंधे මතාපිතා බාතා නිවාස ශරනම් සෘතු ගතිර නාරයන ඉ උපන ශදප වදතකියම් කवाයමයම් आමන ධරයාම වහ මචනකාමග ම ඒද බහ मुखම් පවති. චචම් ही මන කृष්ण इහි අजන है.

සටකපමහමුණහැ ්‍රක්ෂසිය ಮೂලවस्थತवा ආජන්ම භගවන්තම්යව ධ්‍යාතවත ධ්‍යානම් ක්‍රතවත තේවදන්තී ඉද්‍රයානි බලවී තරහි අස්මාකම් ගतिහි වතනව කයිතුග ಯයන. अदेव मत्रंगामंगल मात्र इति भगवन्तं एव प्रार्थयामः तच्च कयं सदा सर्व सर्वदा भवेत इति एतदेव इत श्री स्तोत्र रत्ने वर्तमानस्य पद्यस्य मूलमपि स्यात् भवन्तमेवानुचरं निरन्तरं प्रशांत निशेष मनोरथांतरह कदाहमय कांतिक का नित्यकिं करह प्रहस्यैष्यामि सनातन इति बहु सम्यक बहु सम्यक्स्तु वन्ति श्री यामुनाचार्य भाव भावस्तु अस्मिन् यहाँ यः वर्तते तदेव स एव प्रशांत निशेष मनोरथांतरह मत्रिनांग मंगल मात्र மாற்றே ராய் அம்மா அணியேன் வேண்டுவதீய வதந்தி ஸ்தவந்தி ஷடகூப்பமாமுனத்திறமம் ஜப்ப நின் செம்மா பாதபற்பத் தலசேர்த்து ஒல்லை கைமா துன்பம் கணிந்தவிராணை அம்மா அணியேன் வேண்டுவதீ ஓமீ தவச்சரையோ மைய கைங்க मम प्रार्थना इति ස්තු වන්ති ಶಡකප මහමුණැ. සති ಬහವහ අಥහ මක්තුම් ින්තු අಸಮිහි පුරමය ක්තම් විಶತති නිේහ අත පච විශති ේශ ව අය උපනස සමයහැ හවේතිಿ අ සං්‍රපන ච್චತೆ අ පද್්‍යಯසිය විවරන ಸಾක්ෂාತ ್क्ष महाමंत्रಸಯ भाವ ಇරूपಯತೆ इति ही වदति चाರಯතු උපदೇश nyaಾත किच सू नಮ නාರಯನಯ ಇतिही महाමंत्र ತ तिಪदಯ भाग್ರೆ मತತೆ අ ಉ මಯ अಪಾत्मा अ බರಮत्मा अभधಿಯತೆ නී ගෝවින්දා වනක්ක ඉ්‍යාදී පධාන භගවන්තම් සූචයන්ති තතුර වනකේ ඉත්‍යනයනෑ යහැ ඒවකාරහ තතුර වට්ටත ඕම්කාරය ස සත නම් ඉත්‍යනයන මකාරසිය අර්ථහ ූතහ අර්ථ ූතහ ජීවත්ම ස සූචත

ගුරුම් සමධිකය ාතම් අත්‍රීව ස්ථාපයති අනේන උපයාාසහ සමත්තහ भाවති ශ්‍රමතිගෝත ඒන ශමතය රන් ජාය නමහ ශ්‍රමතේශී නිගමන් තමහා දේශිකාය නමහා දැනවාදහ.